चिन्मुद्रया बोधितं प्राक्कुण्डीवरदण्डशिष्यसहितं पद्मासनस्थं विभुं भाले भस्मधरं सुधाकरनिभं रुद्राक्षहारागले श्रीमच्छङ्करपूज्यपादमनिशं ध्यायाम्यहं सद्गुरुं भस्मोद्धूलितसर्वाङ्गं काञ्चनाभं यतीश्वरं दण्डं च ज्ञानमुद्रां च बाहुभ्यां दधतं क्रमात् षण्मतस्थापकं लोके कलौ शङ्करदेशिकं ध्यायेऽहं भगवत्पादमद्वैतज्ञानदायकं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागीशाद्याः सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्या स्युस्तन्नमामि गजाननं यत्कारुण्यकणस्पर्शान् मूको वाचस्पतीयति ब्रह्मोपेन्द्रशिवैर्वन्द्यां नौमि तां वागधीश्वरीम् यस्य निःश्वसितं वेद यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। आदौ शान्तिपाठं पठित्वा आरम्भं कुर्मः। भूमिमुपस्पृशेत् अग्न इळा नम ऋषिभ्यो मन्त्रगर्भ्यो मन्त्रपतिभ्यः नमो वो अस्तु देवेभ्यः शिवानः शन्तमा भव सुमृळीका सरस्वती माते व्योमसन्दृशी। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्यसेम देवहीतं यदायुः शन्ना इन्द्राग्निभवतामवोभिश्शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा आसुविताय संयोश्शन्न इन्द्रा आपूषणा वाजसातौ स्तुषे जनं सुव्रतं नव्यासीभिर्गीर्भिर्मित्रावरुणा सुम्नयन्ता त आगामन्तु त इह श्रुवन्तु सुक्षत्रासो वरुणो मित्रो अग्निः कया आनश्चित्र आभूवदूती सदा वृधसखा कया शचिष्ठया वृता कस्त्वा सत्यो मदा नाम हिष्ठो मत्सदन्धसः दृढाची दारुजेवसु अभीषुणसखी नाम विदाजरितॄणां शतं भवास्यूतिभिः स्यो न पृथिवी भवानृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः ओष्ठापिधाना नकुलीदन्तैः परिवृता पविः सर्वस्यैवाच ईशाना चारुमामिह वादयेत्। ॐ उदितशुक्रियं दधे तमहमात्मनि दधे अनुमामयि त्विन्द्रियं मयि श्रीर्मयि यशः सर्वस्य प्राणस्य बलः उत्तिष्ठाम्यनुमा श्रीः उत्तिष्ठत्वनुमायन्तु देवताः अदब्धं चक्षुरिषितं मनः सूर्यो ज्योतिषां श्रेष्ठो दीक्षे मामाहिंसीः तच्चक्षुर्देवहीतं शुक्रमुच्चरत् पश्ये एम शरदशतं जीवे एम शरदशतं त्वमग्ने व्रतपासि देव आमर्त्येष्वा त्वं यज्ञेष्वीड्याः शन्नो मित्रश्यं वरुणश्यन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविरावीर्म एधि वेदस्य महाणीस्थश्रुतं मे मा प्रहासीर्नेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवत्ववतु मामवतु वक्तारमवतु वक्तारम्। ॐ
ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಸಭಾಯೈ ನಮಃ. ಸಂಸ್ಕೃತಭಾರತ್ಯಾः ಪದಸಂಜ್ಞಕೆ ಭವನೆ ವೇದಮಹೋತ್ಸವस्य ತೃತೀये ದಿವसे अद्य पुनः वयं क्रमागतम् उपनिषद्विचारं कर्तुम् उपस्थिताः. रामानन्दमहोदयस्य अनुरोधेन पूर्वं यत् चिन्तितं तस्य सकृत् संक्षेपेण पुनः सिंहावलोकनमिव कृत्वा अग्रे गच्छामः इति. संस्कृतभारत्याः पदे इदं प्रवर्तते, अतः अत्र संस्कृतम् एव वरं न अन्यत्, कृपया क्षम्यताम्. वेदविचारः कर्तव्यः, वेदाभ्यासः कर्तव्यः, शास्त्रस्य आदेशः द्विजः नित्यं वेदाध्ययनं कुर्यात्. आचार्याः अपि वेदो नित्यमधीयताम् इति आदिशन्ति. वेदस्य अभ्यासः, वेदचिन्तनं त्रिविधं भवति. तत्र वदन्ति स्वरूपतः, अर्थतः, प्रयोगतः. स्वरूपतः वेदाभ्यासः नाम संहिता पाठमारभ्य घनपाठपर्यन्तं सर्वान् पाठान् पठित्वा नित्यं स्वाध्यायः कर्तव्यः स्वरूपतः भवति. अर्थतः नाम विचारः, वेद अर्थविचारः. प्रयोगतः इत्युक्तौ अनुष्ठानम्. इदानीं वयं प्रातःकाले स्वरूपतः वेदस्वाध्यायं कुर्वन्तः स्मः. ऋग्वेदसंहितायां 10 मण्डलानि सन्ति. तेषु 6 मण्डलानि अद्य समाप्तानि. श्वः 7-8ममण्डलयोः पाठः भविष्यति. ततः परं यथाशक्ति 9ममण्डलस्यापि आरम्भः भविष्यति. संहितायां 10 मण्डलानि सन्ति. तस्मात् ऋक्संहिता दाशतयी इति नाम्ना अपि प्रसिद्धा अस्ति. ततश्च ब्राह्मणम्, आरण्यकं, तत्रैव उपनिषत्, पुनः षडङ्गानि. एवं 10 ग्रन्थानाम् अभ्यासः यः करोति सः दशग्रन्थी इति प्रसिद्धिः. नाम सांग संपूर्ण स्वाध्यायी इति दक्षिणदेशे वदन्ति. सांगस्वाध्यायी इति. यथाशक्ति अद्य अत्र षडङ्गसहितस्य सम्पूर्णस्य वेदस्य पारायणम् अस्मिन् महोत्सवे भवतु इति विचारः अस्ति. तदर्थं प्रवृत्तिः अपि.
विचारार्थं वेदः काण्डद्वयोपपाद्यः कर्मकाण्डं ज्ञानकाण्डं। कर्मकाण्डस्य विचारः अस्मिन् प्रसंगे न स्वीकृतः, ज्ञानकाण्डस्य विचारः भवतु इति आरब्धम्। कर्मज्ञानयोः मध्ये उपासनाकाण्डं वेदेनैव बोधितमस्ति। तत्र अस्माभिः आरम्भः कृतः, नाम आरण्यकमिति। आरण्ये पठ्यते इति आरण्यकम्। तत्र अरुणप्रश्ने अपि वयं स्मरामः अरण्ये धीरन् इति। तत्र ऋग्वेदस्य आरण्यकेषु 5 आरण्यकानि सन्ति। तत्र प्रथमारण्यकं महाव्रतम् इति नाम्ना प्रसिद्धमस्ति, पञ्चमारण्यकमपि महाव्रतम् इति नाम्ना एव, चतुर्थमारण्यकं महानाम्नी आरण्यकविधि। द्वितीय तृतीयारण्यकौ उपनिषत् इति नाम्ना प्रसिद्धे। तयोः विचारः यथाशक्ति कुर्मः। तत्र द्वितीयारण्यके तृतीयारण्यके आहत्य प्रायः 10 अध्यायाः सन्ति। कर्मकाण्डं समाप्तं, ज्ञानकाण्डस्य आरम्भः कर्तव्यः। तत्र एवं ग्रन्थः अस्ति, एष पन्था एतत् कर्म एतत् ब्रह्म एतत् सत्यम्। वेदेन बोधितः यः मार्गः सः एव अस्माकं पन्थाः मार्गः। तत्र संहितायां ब्राह्मणे प्रतिपादितानि कर्माणि एव अस्माभिः कर्तव्यानि, तान्येव अस्माकं कर्माणि, एतत् कर्म इति सूचितं। ततश्च ज्ञानकाण्डे प्रतिबोधितं ब्रह्मतत्त्वमेव विचारार्थं स्वीकर्तव्यं। तस्मात् एतद् ब्रह्म नाम पूर्ववर्ती ग्रन्थे यत् प्रतिपादितं तत् कर्म, उत्तरग्रन्थे यत् प्रतिपाद्यते तद् ब्रह्म। तत्र यद् ब्रह्म अस्ति तत् सत्यम्। एवं एष पन्थाः एतत् कर्म एतद् ब्रह्म एतत् सत्यम् इति उक्त्वा तस्मात् न प्रमाद्येत्। तत्र प्रमादो न कर्तव्यः। आलस्येन वा अश्रद्धया वा वेदाध्ययने अप्रयत्नः न भवेत्। तर्हि अवश्यं प्रयत्नेन वेदाभ्यासः कर्तव्यः। अवश्यं वेदाभ्यासः कर्तव्यः इत्यस्य अन्यः अर्थः कः? अन्यत्र मनः न भवेत्। पुनः अग्रे वदन्ति तन्नातीयात्। इदं मार्गम् इमानि कर्माणि इदं तत्त्वज्ञानम् अतिक्रम्य अन्यत्र न गच्छेत्। यतोहि एतत् सत्यम्, एषः मार्गः, अतः अनेनैव मार्गेण अस्माभिः गन्तव्यम्। पूर्वजाः इदं न त्यक्तवन्तः, नैहत्यायन् पूर्वे। पूर्वजाः अपि अनेनैव मार्गेण गतवन्तः। अनेनैव मार्गेण गच्छन्तः ते सर्वे परमसुखं प्राप्तवन्तः। ये पुनः त्यक्तवन्तः ते परा बभूवुः। ते
परम सुख त्यक्ताः दुःखभागिनः अभवन्। तर्हि तेषां का गतिः जाता? तर्हि तदर्थम् एकं मन्त्रं दर्शयति। प्रजाः तिस्रो अत्यायमीयुर्न्यन्या अर्कमभितो विविश्रे बृहद्धतस्थौ भुवनेष्वन्तः पवमानो हरिता विवेश इति। सामान्यतः लोके वयं पश्यामः, अधिकाः जनाः यथा पूर्वं महोदयेन कथितं शास्त्रवचनं गुरुवचनम् अनुसृत्य जीवन्तः अल्पाः भवन्ति। शास्त्रवचनम् अतिक्रम्य गुरुवचनम् अतिक्रम्य स्वेच्छया जीवनमेव अधिकानाम् अस्ति। तादृश्यः प्रजाः एव अधिकाः दृश्यन्ते लोके। किञ्च तासां सद्गतिः न भवति। तर्हि किं भवति? पङ्गावगधाश्चेरपादाः नाम केचन पक्षियोनिषु जायन्ते, केचन धान्यरूपेण जायन्ते, केचन सर्पादियोनिषु जायन्ते। एवं प्रकारेण दुःखम् अनुभवन्ति। किञ्च ये पुनः वेदवचनं शास्त्रवचनं गुरुवचनं यथावत् पालयन्तः अनेन मार्गेण जीवन्ति, एतद् ब्रह्म सत्यम्, एतदेव सत्यम् इति चिन्तयित्वा तस्य प्राप्तये तस्य लाभाय एव विचारं कुर्वन्ति, ते पुनः उत्तमां गतिं लभन्ते। तर्हि तेषाम् उत्तमा गतिः कीदृशी? तत्र कथितं बृहद्धतस्थो भुवनेष्वन्तः पवमानो हरिता विवेश। ते सर्वे अन्या अर्कम् अभितो विविश्रे उपास्य देवं प्राप्नुवन्ति। सूर्यमण्डलं गच्छन्ति स्वकर्म फलेन। तत्र गत्वा प्रकाशन्ते, तेषाम् उत्तमा गतिः भवति, तेषाम् उत्तमानि सुखानि भवन्ति। तत्र वायुः, सूर्यः एते सर्वे तान् रक्षन्ति। एवं प्रकारेण मन्त्रलिङ्गम् एवम् आरम्भः अस्ति अत्र उपनिषदः। तदनन्तरं तत्त्वचिन्तनमारब्धं। तत्त्वचिन्तने उक्थमुक्थमिति वै प्रजा वदन्ति इति मूलं ग्रन्थः। उक्थमिति पदस्य व्याख्यानं बहु सम्यक् कुर्वन्ति। वयम् एतत् सर्वं सायणाचार्याणां भाष्यानुरोधेन पश्यन्तः स्मः। सायणाचार्याः भगवत्पूज्यपादानां शङ्कराचार्याणां यः अद्वैतसिद्धान्तः तं सिद्धान्तं दृढीकर्तुमेव वेदस्य व्याख्यानं कुर्वन्ति। तथा ते स्वयं भाष्ये अपि लिखन्ति। यतो हि इतः पूर्वम् एषः कर्माणि समाप्य इदानीम् उपासनायां प्रवृत्तः, अतः अन्य निदर्शनेन उपासनायां
तस्य सुलभतया प्रवृत्तिः न शक्यते, अपि तु कर्मानुष्ठाने ये विशेषाः सन्ति तत्रैव उपास्य दृष्टिं कृत्वा शनैः शनैः सः अग्रे ब्रह्मविचारे प्रवेष्टुम् अर्हति इति कृत्वा महाव्रतमिति अन्तिमं कर्म। महाव्रते प्रातःसवने निष्केवल्यशस्त्रम् इति एकं शस्त्रं भवति। तस्मिन् शस्त्रे पृथिवीध्यानमस्ति। तत्र च गायत्र्यशीतिः, उष्णिकशीतिः, बार्हति अशीतिः एवं तिस्रः अशीतयः पठ्यन्ते। तत्र च पृथिवी, अंतरिक्षं, द्युलोकः तस्य ध्यानं भवति। पृथ्वीलोकस्य ध्यानम् इत्यत्र तात्पर्यं पृथ्वीलोके यः मुख्यः पदार्थः सः नाम अग्निः। अंतरिक्षलोके मुख्यः वायुः, द्युलोके मुख्यः आदित्यः। अत्र तिस्रः एव देवताः इति वैदिकसाहित्ये तत्र तत्र आगच्छति। अग्निः, वायुः, सूर्यः। तर्हि अग्निः इति कश्चन गणनायकः, वायुः इति गणनायकः, सूर्यः इति गणनायकः। अग्निगणे अनेके भवन्ति, वायुगणे अपि अनेके भवन्ति, सूर्यगणे अपि अनेके भवन्ति। ततः फलरूपेण सः किम् इच्छति? तर्हि अन्न समृद्धि। तथा रूपेण यत् चिन्तनं तेन तत्र सः उक्थबुद्धिं करोति, कुर्यात्। कुत्र? पृथिव्याम् उक्थबुद्धिः कुर्यात्। पुनः अंतरिक्षे उक्थबुद्धिं कुर्यात्, द्युलोके उक्थबुद्धिं कुर्यात्। एवं यदा भवति तेन सः फलं प्राप्नोति। एवं किम् आधिदैविकम् उक्थोपासनं निवेदितं। तदनन्तरम् आध्यात्मिकम् उक्थोपासनम् अपि तदनन्तरं यदा आधिदैविकम् उक्थोपासनं कृत्वा सः किञ्चित् विचारे अग्रे गच्छति, अवगच्छति, विचारे प्रवृत्तो भवति, तत्र सूक्ष्मताम् अवजानाति, तदानीं ततोपि सूक्ष्मध्यानार्थं विद्या तं प्रेरयति साधकम्। अग्रे सूक्ष्मे प्रेरणावसरे आध्यात्मिकचिन्तनम् आरब्धं। तत्र वदति तस्य मुखमेवोक्तं, मुखमेव उक्तस्थानीयम्। तर्हि मुखे आदौ वाग्ध्यानं, नासिकायां प्राणध्यानं, ललाटे चक्षुध्यानम्। एवं प्रकारेण यत्त्रयं पूर्वं तदेव त्रयम् अत्रापि। किञ्च तत्र स्थूलध्यानम्, अत्र सूक्ष्मध्यानम्। पृथिवी, अंतरिक्षं, द्युलोकः एते स्थूलपदार्थाः। मुखं, नासिका, ललाटम् एते सूक्ष्मपदार्थाः। तत्र विद्यमानः अग्निः, वायुः,
आदित्यः ते जगन्निर्वहणे समर्थाः। अत्र विद्यमाना वाक् अग्निरूप। नासिकायां प्राणः, ललाटे चक्षुः, एते सर्वे पुरुषस्य किं स्वरूपं रक्षन्ति, अग्रे नयन्ति। एवं प्रकारेण स्थूलध्यानानन्तरं सूक्ष्मध्यानम् उक्त्वा यः एवं प्रकारेण उक्तचिन्तनं करोति सः अत्ता भवति, तथैव अन्नमपि भवति। नाम सः एव भोग्यः भवति, सः एव भोक्ता अपि भवति। उभयरूपेण अन्नमन्नादसम्बन्धः इति यद् वदन्ति तत् सिद्ध्यति। तस्य अन्नसमृद्धिः उत्तमा भवति। एवं प्रकारेण फलं कथितम्। एतावत्पर्यन्तम् अस्माभिः ह्यः परह्यः चिन्तितं। ततः अग्रे अद्य गच्छामः। एवं संक्षेपतः पूर्वतनं चिन्तनं कृत्वा आदिभौतिकं चिन्तनम् आध्यात्मिकं चिन्तनं आदिदैविकं चिन्तनम् आध्यात्मिकं चिन्तनं समाप्य इदानीं तस्मिन्नेव निष्कैवल्यशस्त्रे शरीरदृष्टिं विधत्ते। तर्हि ग्रन्थः कथमस्ति पश्यतु। पुरुष एवोक्तमयमेव महान् प्रजापतिः अहमुत्थमस्मि इति विद्यात्। एतत् समाप्तं खलु। पूर्वत्र उक्तेषु पुरुषत्वदृष्टिं विधातुं पुरुषस्य महत्त्वम् अयमेव महान् इति अभिहितं। तदेतन्महत्त्वम् उपपादयति। पूर्वतनचिन्तनेन उक्ते पुरुषत्वदृष्टिम् उक्त्वा पुरुषः महान् इति निरूपितम्। तस्य महत्त्वं कीदृशं तदिदानीम् इतोपि विस्तरेण वदन्ति। तत्र विद्या एवमस्ति। अथातो रेतसः सृष्टिः, प्रजापतेरेतो देवाः, देवानां रेतो वर्षं, वर्षस्य रेत ओषधयः, ओषधीनां रेतोऽन्नम्, अन्नस्य रेतो रेतः, रेतसो रेतः प्रजाः, प्रजानां रेतो हृदयं, हृदयस्य रेतो मनः, मनसो रेतो वाग्, वाचो रेतः कर्म। इयमत्र विद्या। अस्य चिन्तनं पुरुष एवोक्तम् इति यत् कथितं तदनन्तरं यतो हि पुरुषः उक्तमस्ति अतः तस्य वैशिष्ट्यं वक्तव्यं। तस्य वैशिष्ट्यकथने कश्चन क्रमं दर्शयति विद्या। रेतसृष्टिः इति विद्या। रेतः सारभूतं तत्त्वम्। प्रजापतेः जगदीश्वरस्य रेतः सारभूतं कार्यं देवाः। प्रजापतिः जगदीश्वरः सृष्टिकर्ता, तस्य सारभूतं यत् कार्यं तन्नाम देवाः सन्ति। सृष्टिप्रकरणे अन्यत्र वदन्ति त्रिविधा सृष्टिः सात्विकी, राजसी, तामसी। तामससृष्टिः इत्युक्तौ स्थूलपदार्थाः,
राजससृष्टिः इत्युक्तौ इन्द्रियाणि, सात्विकी सृष्टिः इत्युक्तौ इन्द्रियेषु देवतत्वं, देवतांशः नाम चिदंशः। अयं विषयः बहुत्र चर्चितः। रूपं सर्वपदार्थेषु विद्यते। रूपमिति स्थूलपदार्थः तामसी सृष्टिः। रूपग्रहणं चक्षुरिन्द्रियेण भवति। चक्षुरिन्द्रियमिति यदस्ति सा राजसी सृष्टिः। केवलं चक्षुरिन्द्रियेण रूपग्रहणं शक्यते वा? तर्हि तथा नास्ति। चक्षुरिन्द्रिये सत्त्वे अपि तत्र चैतन्यम् आवश्यकं, तत्र देवताप्रवेशः आवश्यकः। तदेव उपनिषदः वदन्ति, आदित्यः चक्षुर्भूत्वा अक्षिणे प्राविशत्। आदित्यः चक्षुर्भूत्वा अक्षिणे प्राविशत्। अथवा वेदवाक्यं वयं पश्यामः, सूर्यो मे चक्षुषि श्रितः। सूर्यो मे चक्षुषि श्रितः। चक्षुः अस्ति, किञ्च तत्र यदि सूर्यः नास्ति तर्हि दर्शनशक्तिः न भवति। तर्हि इन्द्रियमिति किं वदामः, तत्र पुनः भूतपदार्थः, सा राजसी सृष्टिः। किञ्च तत्र या देवता सूर्यः, तत्र यः सूर्यप्रवेशः सः चेतनः पदार्थः। तर्हि चेतनः पदार्थः सात्विकी सृष्टिः। ते देवाः अनेके सन्ति, शरीरे प्रविशन्ति, पुरुषशरीरे प्रविशन्ति। यथा सूर्यो मे चक्षुषि श्रितः, अग्निर्मे वाचि श्रितः, दिशो मे श्रोत्रे श्रिताः। एकादश देवताः शरीरे एकादशसु अंगेषु निवसन्ति। सा सात्विकी सृष्टि। सृष्टौ सारभूतः पदार्थः कः? सर्वत्र विद्यमानो रूपं सः सारभूतः पदार्थो वा? चक्षुरादि इंद्रियाणि सारभूतः पदार्थो वा? मात्राग्रहण सामर्थ्यं यस्य सः सात्विकांशः सारभूतः पदार्थो वा? तर्हि सारभूतः पदार्थः ज्ञानग्राहकः एव। ज्ञानग्रहणन्तु देवता प्रसादेन, देवता वास्तव्येन एव सिद्ध्यति, अन्यथा न सिद्ध्यति। तस्मात् अथातो सृष्टिः प्रजापते रेतो देवाः। प्रजापते रेतो देवाः इत्यत्र तात्पर्यम् एवं चिन्तनीयम्। यद्यपि सर्वमपि प्रजापतिना एव निर्मितं, तथापि प्रजापतिसृष्ट पदार्थेषु सारभूतं यद्देवता तत्त्वं चैतन्यं सः एव सारभूतः पदार्थः। अस्तु, ते देवाः किं कुर्वन्ति? तर्हि देवानां रेतः वर्षम्
यद्यपि देवाः अपि बहुविधानि बहूनि कार्याणि कुर्वन्ति, तेषां सामर्थ्यम् अत्यधिकमस्ति। महाभाग्याद्देवतायाः इति निरुक्ते विचारः अस्ति, देवतास्वरूपचिन्तने विचारः अस्ति। किञ्च तेषां सारभूतं कार्यं किं? जगद्रक्षणार्थं, सर्वेषां पोषणार्थं देवतानां मुख्यं सारभूतं कार्यमस्ति वृष्टिः। वृष्टिं विना जगत् न तिष्ठति। वृष्टिः देवतानुग्रहं विना न भवति, सुवृष्टिः। तस्मात् एषः सर्वविचारः कर्तव्यश्चेत् पुनः विषयः अधिकः भवति। तत्र शास्त्रे वाक्यं प्रसिद्धमेव अस्ति, गीतायां स्वयं भगवान् अपि वदति, अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः, यज्ञात् भवति पर्जन्यः, यज्ञः कर्मसमुद्भवः इत्यादि। तस्य स्वरूपं दर्शयति अन्यत्र। अग्नौ प्रास्ताहुतिः सम्यक् आदित्यमुपतिष्ठते, आदित्यात् जायते वृष्टिः, वृष्टेरन्नं ततः प्रजाः। अतः देवतानां सारभूतः पदार्थः वृष्टिः, वर्षं। तदेव अत्र कथितं, देवानां रेतो वर्षं। वृष्टिः पतिता। वृष्टेः सारभूतः पदार्थः कः? वर्षस्य रेतः ओषधयः। तटाकेषु वृष्टिः पतति, पर्वतेषु पतति, नदीषु भवति, समुद्रे भवति। सः सारभूतः पदार्थो न। वृष्टेः सारभूतः पदार्थः ओषधयः। ओषधयः इत्युक्तौ अमरकोशे वदति, ओषध्यः फलपाकान्ताः। ओषधिः इत्यस्य लक्षणमस्ति फलपाकान्ताः। फलपाकेन येषाम् अन्तः भवति सा ओषधिः। उदाहरणं, वयं व्रीहिभक्षकाः, अस्माकं भोजनं व्रीहयः। व्रीहयः कथं भवन्ति? आदौ वयं व्रीहयः भूमौ बीजरूपेण वपामः, तदनन्तरं सस्यम् आगच्छति। सस्यस्य उपरि पुनः एकस्य व्रीहि कणस्य तृणे सहस्रशः व्रीहयः जायन्ते। यदा व्रीहयः सिद्धाः भवन्ति, तदनन्तरं पुनः तत्र किमपि जायते वा? तन्नश्यति, तत्तृणं नश्यति। व्रीहीणां फलं किं? व्रीहयः। अस्माभिः व्रीहि भूमौ वप्ताः, फलरूपेण व्रीहयः आगताः, नाम सस्यम् आगतं। ततः वयं धान्यं स्वीकुर्मः। धान्यस्वीकरणानन्तरं तत्तृणं पुनः किमपि करोति वा? नश्यति। फलपाक अन्तः। यदा फलं पक्वं भवति तदा अन्तः भवति तस्य। फलपाकेन अन्तः भवति। एतत् औषधिलक्षणम्। अन्याः वनस्पतयः, वृक्षाः, वृक्षाः अन्ये, वनस्पतयः अन्याः, गुल्माः, गुल्मानि अन्यानि, औषधयः अन्याः। एषः एव भेदः। वनस्पतयः इत्युक्तौ तत्र पुनः पुनः आगच्छति। एकवारं वयं फलानि स्वीकुर्मः, पुनः पर्याये पुनः फलानि आगच्छन्ति। तत्तु तथैव तिष्ठति। वृक्षः वा वनस्पतिर्वा तथैव तिष्ठति। पुष्पाणि पुनः पुनः आगच्छन्ति।
मालतीपुष्पमिति चिन्तयतु। मालतीपुष्पस्य किं वदामः, लता। एकवारं फलप्रदानेन लता नश्यति वा? न। कालान्तरम् आगामिनि वर्षे पुनः तस्यामेव लतायां पुनः फलानि पुष्पाणि विकसन्ति। किञ्च व्रीहीणां तथा नास्ति, यवानां तथा नास्ति। तदेव ओषध्यः फलपाकान्ताः। फलपाकेन येषाम् अन्तः जायते ताः ओषधयः। वर्षस्य रेतः ओषधयः। यद्यपि सर्वं नाम लताः, तृणानि, गुल्मानि, वृक्षाः, जलाशयाः, कूप्यः, वाप्यः, नद्यः, समुद्राः, तटाकाः, सर्वेषाम् आधारः वृष्टिः। सर्वेषां पूर्णं पोषणं वृष्ट्या एव जायते। पशुपक्षिणः सर्वे वृष्ट्या एव जीवन्ति। नित्यं पानार्थं स्नानार्थं जलं वृष्ट्या एव लभ्यते। किञ्च वृष्टेः रेतः का किं? वृष्टेः रेतः ओषधयः। अन्ये गौणपदार्थः, रेतः पदार्थः ओषधयः। एवम् अवगतं खलु? महोदय, रेतं नाम तत्र रेतः नाम सारभूतः पदार्थः। तेषां च देवानां रेतः सारभूतं कार्यं वर्षम्। वनस्पतीनामपि आयुः भवति, कालार्थमेव भवति। सत्यं। घर्मकाले संतप्ता भूमिः वर्षेण आप्यायते, ततः अस्य सारत्वं। तस्यापि वर्षस्य सारम् ओषधयः प्राणि उपकारकत्वात्। न हि तद्वृष्टिकार्यमपि पङ्कादिकं प्राणिभिः सेव्यते। पङ्कः अपि वृष्टिकार्यमेव, किञ्च तेन जनानां लाभः नास्ति। जनानां लाभः अन्नेन भवति। ओषधीनां सारः कः? ओषधीनां रेतो रेतः। ओषधीनाम् अपि अन्नं सारं, न तु पलालतुषादिकम्। व्रीहयः प्राप्ताः, तत्र तस्य उपरि तुषा भवति। तुषा सारभूतः पदार्थः न। तत्र पलालम् अपि भवति, सः सारभूतः पदार्थो न, अपि तु तस्य सारभूतः पदार्थः अन्नमेव। पुनः बीजार्थमपि ओषधयः रक्ष्यन्ते, अन्यत्रापि उपयुज्यन्ते, किञ्च तत्र सारं नास्ति। ओषधीनां सारभूतः पदार्थः अन्नमेव। ओषधीनां रेतोन्नम्। अन्नस्य रेतः कः? अन्नस्य रेतो रेतः। अन्नस्यापि रेतः सारं, न तु पुरुषादिकम्। अस्माकं सर्वं शरीरम् अन्नेनैव जायते खलु। अत्र विद्यमानाः सप्तपदार्थाः रक्तमज्जा वसा मांसा अस्थीनि सर्वमपि अन्नादेव जायते। पुनः पुरीषादिकं मलादिकमपि अन्नेनैव जायते, किञ्च सः अन्नभूतः पदार्थ सारभूतः पदार्थो न। अन्नस्य सारभूतः पदार्थः रेतः एव। अत्र रेतः नाम वीर्यं। पुरुषशरीरे विद्यमानः यः अन्तिमः पदार्थः वीर्यमिति वदन्ति, शुक्रमिति वदन्ति, सः। अन्नस्यापि रेतः सारं, न तु पुरीषादिकं। तर्हि रेतसः सारं किं? नाम वीर्यस्य सारं किं? रेतसो रेतः प्रजाः। रेतसः रेतः प्रजाः एव। रेतसः अपि सारं पुत्रादिरूपाः प्रजाः, न तु वन्ध्यायाम् उत्सृष्टस्य सारत्वमस्ति। केवलं कामवशात् स्त्रीसम्बन्धेन यद् रेतस्खलनं
सः रेतस्य सारभूतः पदार्थो न, तत्र तु तस्य वैयर्थ्यं भवति। रेतसः सारभूतः पदार्थः किं? प्रजाः। रेतस्य रेतः प्रजाः। तर्हि प्रजानां सारं किं? प्रजानां रेतः किं? प्रजानां रेतो हृदयं। प्रजानामपि सारं हृदयपुण्डरीकम्। यद्यपि शरीरे अनेके अवयवाः सन्ति, शिरः अस्ति, मुखमस्ति, हस्तौ पादौ उदरं, किञ्च मुख्यः पदार्थः कः? सारभूतः पदार्थः कः? तर्हि हृदय। विज्ञानदृष्ट्या शरीरस्य सारभूतः पदार्थः हृदयमित्यत्र अन्यानि कारणानि सन्तु नाम, किञ्च अत्र सारभूतः पदार्थः हृदयम् इति कथने तात्पर्यं किमित्युक्तौ ईश्वरः हृदये तिष्ठति। ईश्वरस्य स्थानभूतम् इदम् इति कारणेन पुरुषस्य रेतः हृदयम्। पुरुषे ईश्वरः तिष्ठति। शरीरमित्युक्तौ मन्दिरं, रथः, तर्हि तत्र स्वामी कः? ईश्वरः। सः कुत्र तिष्ठति? सः मस्तकेन तिष्ठति, हस्ते नास्ति, मुखे नास्ति, नासिकायां नास्ति, नेत्रेयोः नास्ति, पादयोः नास्ति, हस्तयोः नास्ति, सः हृदये तिष्ठति। तस्य हृदये अवस्थानम् उपनिषत्सु प्रतिपाद्यते एव। अधो निष्ट्या वितस्त्यान्ते नाभ्यामुपरि तिष्ठति। निष्टिः नाम कण्ठकूपः। अधो निष्ट्या वितस्ति, वितस्ति, अधो निष्ट्या वितस्ति, नाभ्यामुपरि वितस्ति। नाभ्यामुपरि वितस्तिः, निष्ट्याः अधः वितस्तिः, तत्र नाम हृदयाकाशे। अतः प्रजानां रेतः हृदयं। तर्हि हृदयस्य सारभूतः पदार्थः कः? हृदयमपि बहूनि कार्याणि करोति। हृदयस्यापि अनेके विषयाः सन्ति। तर्हि हृदयस्य सारं मनः, ज्ञानशक्तियुक्तत्वात्, न तु मांसमयानाम् अष्टदलानां तच्छक्तिः। हृदयमित्युक्तौ अपि कश्चन मांसगोलकः, तत्र रक्ताभिसरणम् इत्यादि कार्याणि भवन्ति। सः सारभूतः पदार्थो न, तत्र या ज्ञानशक्तिः, तत्र मनः इति कथनेन अन्तःकरणम्, अन्तःकरणम् इति कथनेन चतुष्टयं, मनोबुद्धि चित्त अहङ्कारः, सः सारभूतः पदार्थः। मनसः सारभूतः पदार्थः कः? मनसः कार्याणि बहूनि सन्ति। मनसः सारभूतं कार्यं भवति वाक्। मनसोरेतो वाक्। यद्धि मनसा ध्यायति तद्वाचा वदति। श्रुतेः वाचः मनः कार्यत्वम्। वेदे वाक् मनः कार्यमिति प्रतिपादितमस्ति। न तु मनसः उत्पन्नानां रागद्वेषादीनां वेदवत्सारत्वमस्ति। रागः मनसः कार्यं, द्वेषः मनसः कार्यं, सुखानुभूतिः मनसि एव भवति, दुःखानुभूतिः मनसि एव भवति, क्रोधः मनसि एव आगच्छति, प्रेम मनसि एव भवति। किञ्च ते पदार्थाः न सारभूताः। मनसः सारभूतः पदार्थः वाक्, वाणी एव। वेदस्य वाचः सारभूतं किं? तर्हि वदन्ति मनसोरेतो वाक्, वाचो रेतः कर्म। वाचः सारभूतं कार्यं कर्म एव, न तु केवलं भाषणम्, अपि तु कर्म।
न तु मनसः उत्पन्नानां रागद्वेषादीनां वेदवत् सारत्वमस्ति। वेदस्यापि सारम् अग्निहोत्रादिकं कर्म। वैदिकमन्त्राणां तदनुष्ठानार्थत्वात्। तदिदं कर्म पूर्वस्मिन् जन्मनि कृतं सत् इह जन्मनि वेदशास्त्रकर्मानुष्ठान ब्रह्मोपासन ब्रह्मज्ञानयोग्य पुरुषो भवति। यत् पूर्वस्मिन् जन्मनि पुरुषः वेदप्रतिपादितं कर्म करोति, एवं प्रकारेण सारभूतं यत् वैदिकं कर्म सर्वस्यापि सृष्टेः सर्वस्यापि विश्वस्य सारभूतं किं वैदिकानुष्ठानम् इति अत्र तात्पर्यं खलु क्रमशः आगतं। सर्वस्यापि सारभूतं सारं सारं गृहीत्वा प्रदर्शितं। कर्मस्य सारं तथा अग्रे आगच्छति। कर्म पूर्वस्मिन् जन्मनि कृतं कर्म इह जन्मनि तेन किं जायते? वेदशास्त्रकर्मानुष्ठान ब्रह्मोपासन ब्रह्मज्ञानयोग्यः पुरुषो भवति। तेन कर्मणा ताभिः कर्मभिः तैः कर्मभिः नाम वेदप्रतिपादितैः कर्मभिः किं जायते? ब्रह्मोपासनं जायते, ब्रह्मज्ञानयोग्यता सिद्ध्यति। न हि निरतिशयसुकृतम् अन्तरेण ईदृशं जन्म सम्भवति। निरतिशयसुकृतम् अन्तरेण कथं वाक्यप्रयोगः पश्यतु सायणस्य भाषा। दुर्लभं त्रयमेव एतत् देवानुग्रहेतुकं मनुष्यत्वं मुमुक्षुत्वम् इति आचार्याणां भाषा भगवत्पूज्यपादानां विवेकचूडामणौ। अत्र सायणस्य भाषा भवति पश्यतु। निरतिशयि सुकृतमन्तरेण निरतिशयं सुकृतं यस्य नास्ति सः पुरुषशरीरं न प्राप्नोति। तस्मादेव तत्र अग्रे वदन्ति पुनः आचार्याः जन्तूनां नरजन्म दुर्लभम् अतः पुंस्त्वम् अतो विप्रता तस्माद् वैदिकधर्ममार्गपरता विद्वच्चमस्मात् परम्। एवं तत्र विवेकचूडामणौ अस्ति। न हि निरतिशयितसुकृतमन्तरेण ईदृशं जन्म भवति तस्मात् पुरुषः ब्रह्मणः उपासनीयस्य वेदनीयस्य च लोकः स्थानमिति तस्य महत्त्वं सिद्धम्। एवं यः कर्मानुष्ठानं करोति सारभूतं कर्मानुष्ठानं करोति तेन कर्मणा किं सिद्ध्यति? तस्य पुरुषस्य हिरण्मयाख्यः गुणः ज्ञानाय विधीयते। तस्य कश्चन विशिष्टः गुणः जायते कर्मणा। सः इरामयः यद्धि इरामयः तस्मात् हिरण्मयः सः इरामयो भवति। एवं प्रकारेण सारभूतं कर्म सर्वस्यापि सारभूतं यत् कर्म वैदिकं कर्म तस्य अनुष्ठानं करोति सः इरामयो भवति। इरा शब्दस्य एकः अर्थः भूमिः। इरावती धेनुमती भूतं सूयवसिनी मनुषेदशस्य तत्र इरा नाम पृथ्वी। इरा इत्यस्य अर्थः अन्नम् इत्यपि। इरा शब्दः अन्नवाची। सः पुरुषः शिरः पाण्यादियुक्तः अन्नमयः। पुरुषः शरीरे भवति इत्यस्य अर्थः सः अन्नमयः एव अस्ति। अन्नसूक्ते तदेव अस्ति खलु। अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युं तमुजीवातुमाहुः अन्नं ब्रह्माणो जलसं वदन्ति अन्नमाहुः प्रजननं प्रजानां
मोघमन्दं विन्दते अप्रचेताः एवं तत्र वाक्यानि सन्ति उपनिषत्सु अपि अन्नाध्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्ति विसंविशन्ति इति एवम् अन्नमयत्वं यत्पुरुषस्य अस्ति तदेव इरामयत्वम् इरामयः नाम अन्नमयः तदर्थमेव तत्र पुनः अग्रे स वा एष पुरुषोन्नरसमयः यतः कारणात् अयम् इरामयः तर्हि देवतानां प्रत्यक्षप्रीतिः न भवति देवताः परोक्षप्रियाः भवन्ति तस्मात् वेदे वयं तत्र तत्र शृणुमः परोक्षप्रिया इव हि देवाः प्रत्यक्षप्रिया देवाः इति कुत्रापि अस्ति वा वाक्यमस्ति वा यत्र कुत्रापि पश्यामः सर्वत्र परोक्षप्रिया इव हि देवाः तत्रापि हि इति पदम् आगतं केवलं परोक्षप्रिया देवाः इति नास्ति परोक्षप्रिया इव हि यतो हि तत्र ऋग्वेदे कृष्णयजुर्वेदे परोक्षप्रिया इव हि देवाः एतावदेव श्रूयते शुक्लयजुर्वेदे पश्यामश्चेत् तत्र प्रत्यक्षद्विषः इत्यपि आगच्छति परोक्षप्रिया इव हि देवाः प्रत्यक्षद्विषः ते प्रत्यक्षं न इच्छन्ति प्रत्यक्षं द्विषन्ति तस्मात् भारतीयानां यः व्यवहारः सः कस्यापि केनापि सह वार्तालापे वा सम्भाषणे वा प्रत्यक्षनामग्रहणं न कुर्वन्ति तात अय्य गुरो बन्धो एवं किमपि वदन्ति किञ्च पाश्चात्याः तथा नेच्छन्ति अत्र ज्येष्ठकनिष्ठविचारः नास्ति अस्माकं तु शास्त्रमर्यादा अस्ति आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः पत्न्याः अपि नाम ग्रहणं न कर्तव्यं नाम्ना नाहूतव्या पत्नी पत्न्या अपि पतिं नाम्ना न आह्वयेत् नामोच्चारणं तत्र निषिद्धमस्ति गुरोः नाम निर्देशः निषिद्धः अस्ति ज्येष्ठपुत्रस्य नाम अपि न वक्तव्यं तस्मादेव अन्न अप्प अय्य नाना ताता एते शब्दाः आगताः यतोहि प्रत्यक्षं न वक्तव्यं यतोहि देवाः प्रत्यक्षद्विषः परोक्षप्रियाः सन्ति अतः इरामयः शब्दः एव हिरण्मयः इति जातः यथा इदिन्द्रः इदिन्द्रः इति इन्द्रो जातः मादुषः मादुषः इति मानुषः इति जातः यतोहि परोक्षं वक्तव्यं प्रत्यक्षं न वक्तव्यं प्रत्यक्षं तत्र मादुषः इति भवति इदिन्द्रः इति भवति किञ्च देवाः परोक्षप्रियाः इति कारणेन तन्मादुषं सन्तं मानुषमित्याचक्षते परोक्षेण तदेव महान्यासमन्त्रेषु अपि यजुर्वेदे वयं पश्यामः केते मंत्राः तस्मै दशमगुहूतः प्रत्यशृणोत् स दशहूतो भवत् दशहूतो हवैनामैषः तं वा एतं दशहूतगुं सन्तं दशहोतेत्याचक्षते परोक्षेण वस्तुतः सः कः दशहूतः सः दशहूतः दशहूतं सन्तं परोक्षेण दशहोता इति वदन्ति
मोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै सप्तमगुहूतः प्रत्यशृणोत् सप्तमगुहूतः प्रत्यशृणोत् हूतः तस्मै सप्तमगुहूतः प्रत्यशृणोत् स सप्तहूतो भवत् यतो हि सप्तहूतः सः प्रत्यशृणोत् अतः सः सप्तहूतः अभवत् किञ्च सः सप्तहूतः अस्ति तथापि तं सप्तहूत इति पदेन न वदन्ति तर्हि किं वदन्ति सप्तहोता इति वदन्ति किमर्थं परोक्षेण स सप्तहूतो भवत् सप्तहूतो हवै नामैषः सप्तहूतो हवै नामैषः एषः सप्तहूतः नाम तदेव तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतं सन्तम् एनं सप्तहोतेत्याचक्षते हू इत्यस्य हो इति जातं नाम प्रत्यक्षं तत्र निषिद्धं परोक्षम् अङ्गीकृतं तद्वदत्रापि इरामयः सः हिरण्मयः इति कथितः स इरामयः यद्धीरामयस्तस्माद्धिरण्मयः यद्धि यस्मात् कारणात् अयम् इरामयः तस्मात् कारणात् हिरण्मयः इति उपासकानां प्रसिद्धिः इरा हिरण्मय शब्दयोः अक्षराभ्यासात् तथोच्यते यथा अध्यात्मम् अन्नमयः एवं अधिदैवं ब्रह्माण्डरूपेण स्वर्णमयः अध्यात्मं यथा अन्नमयं भवति तथा ब्रह्माण्डं हिरण्मयरूपं भवति तर्हि एवं प्रकारेण रेतसः सृष्टिं यः सम्यक् जानाति अथारो रेतसः सृष्टिः अथातो रेतसः सृष्टिः प्रजापते रेतो देवाः देवानां रेतो वर्षं वर्षस्य रेतो औषधयः औषधीनां रेतोऽन्नम् अन्नस्य रेतो रेतः रेतसो रेतः प्रजाः प्रजानां रेतो हृदयं हृदयस्य रेतो मनः मनसो रेतो वाक् वाचो रेतः कर्म एवं सर्वमपि सारभूतं सारस्य विज्ञानं सारस्य तत्त्वं यः सम्यक् जानाति तस्य फलं वदति हिरण्मयो हवा अमुष्मिन् लोके सम्भवति हिरण्मयः सर्वेभ्यो भूतेभ्यो ददृशे सः स्वयं हिरण्मयः अमुष्मिन् लोके सम्भवति अमुष्मिन् लोके अस्मिन् लोके अमुष्मिन् लोके सः हिरण्मयः सम्भवति आदित्यमण्डले प्रविशति आदित्यरूपेण तं सर्वे पश्यन्ति आदित्योपस्थाने एकं तात्पर्यम् एतदपि अस्ति यत् सर्वदेवतानां सर्वऋषीणां सर्वपुण्यात्मनां दर्शनं तत्र भवति यतो हि सर्वेपि पुण्यात्मानः आदित्ये प्रविष्टाः सन्ति ते एव आदित्यरूपेण दृश्यन्ते अस्मत्पूर्वजानामपि एकस्य सूर्यस्य वन्दनेन सर्वदेवतानां सर्वपितॄणां सर्वऋषीणां वन्दनं भवति तो हि ते सर्वे आदित्यमण्डले तिष्ठन्ति एवं प्रकारेण पुण्यकर्मभिः वयमपि आदित्यमण्डले प्रविशामः एवम् आदित्यमण्डले इति एकं तात्पर्यं नक्षत्ररूपेण भवन्ति इत्यपि तात्पर्यम् पुण्यप्रभावेण ते नक्षत्ररूपेण द्युलोके प्रकाशन्ते क्षीणे पुण्यं मर्त्युलोकं विशन्ति नक्षत्रपातः नक्षत्रं पतति इत्यस्य नाम अर्थः कः पुण्यं समाप्तम् इदानीं द्युलोके स्थानं नास्ति गच्छ पुनः कर्माणि कर्तुं भूमिं गच्छ भारतं गच्छ एवम् अस्तु एवं प्रकारेण रेतससृष्टिकथनेन पुरुषस्य सारभूतं श्रेष्ठत्वं प्रतिपादितं पुरुषः महान्
इति निरूपितम् एतत् सर्वं प्रतिपादितम्। इदानीं पुनः अग्रे गच्छति। स्थूलदेहरूपेण उक्तस्य उपासनम् अभिधाय एतावता स्थूलशरीरस्य उक्तत्वं प्रतिपादितं, नाम श्रेष्ठत्वं प्रतिपादितम्। इदानीं किं वस्तुतः स्थूलदेहः एव उपास्यो वा? न, स्थूलदेहस्तु कथञ्चित् नश्यति। नाम विद्या कथं बोधयति पश्यतु। सः इदमिदानीमेव महाव्रतं समाप्य निष्कैवल्यशस्त्रं पठित्वा उपासनायां प्रवृत्तः। तर्हि निष्कैवल्यशस्त्रे याः देवताः सन्ति तासां देवतानां ध्यानपूर्वकं साधनं वदति। वदन् शनैः शनैः स्वशरीरं प्रति आनीतम् अध्यात्ममिति। किञ्च तत्रापि शरीरे एव पूज्यबुद्धिः कर्तव्या वा श्रेष्ठबुद्धिः कर्तव्या वा? तत्रापि सूक्ष्मपदार्थः कश्चन अस्ति वा? तदर्थम् अग्रे उपासनं वदति। सूक्ष्मदेहात्मकप्राणरूपेण उपासनं वक्तुं प्राणोपाधिकस्य परमात्मनः शरीरे प्रवेशं दर्शयति। प्राणोपाधिकस्य परमात्मनः शरीरे प्रवेशः सूक्ष्मदेहात्मकप्राणरूपेण उपासनं वक्तुम्। इतः परं सूक्ष्मदेहात्मकस्य प्राणरूपस्य उपासनम् आरभ्यते। तत्कथं? तत्र विद्या एवमस्ति। तं प्रपदाभ्यां प्रापद्यत ब्रह्मेमं पुरुषं यत् प्रपदाभ्यां प्रापद्यत ब्रह्मेमं पुरुषं तस्मात् प्रपदे इत्याचक्षते शफाखुरा इत्यन्येषां पशूनाम्। यज्जगत्कारणं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यप्रतिपाद्यं ब्रह्म अस्ति। तदेतत् सृष्टिकाले स्थूलदेहं सृष्ट्वा तं सृष्टम् इमं दृश्यमानं पुरुषशब्दवाच्यं स्थूलं देहं प्रपदाभ्यां पादाग्राभ्यां प्रापद्यत प्रविष्टवत्। मया एवम् अवगम्यते साधुवान् इति जानामि। अत्र अग्निहोत्रादि कर्मभिः पुरुषः आदित्यमण्डलं वा नक्षत्रमण्डलं वा प्रविशति, परन्तु तत्र कालावधिः अस्ति। पुनः अत्र एव आपतति पुनर्जन्म इति। परन्तु पुरुषस्य लक्षणम् आत्मज्ञानमिति। तदत्रं को वा प्रयासः को वा मार्गः इति तस्मिन्नेव मार्गे इदानीम् आरब्धं शनैः शनैः ततः आरभ्य अत्र नयति। न केवलं विद्या कथं करोति? तत्र विद्या कथं बोधयति? यत्र सः अस्ति इदानीं सः कर्मणि प्रवृत्तः अस्ति, तस्य श्रद्धा कर्मणि अस्ति, तस्य परिचयः कर्मणाम् अस्ति। तत्रैव सूक्ष्मदृष्टिम् आदौ जनयति। ततः शनैः शनैः सूक्ष्मां दृष्टिं कुर्वन् स्वशरीरे पश्यतु इति क्रमशः आनयति। एवम् अग्रे सः एव विषयः। तदर्थमेव उपनिषत्। मोक्षः न भवति। तदेव क्रमेण अग्रे आगच्छति। इदानीं तु वयं पठन्तः स्मः। तत्र एव नास्ति यदा, परन्तु अन्तिमं तर्हि शरीरं सृष्ट्वा सृष्टिसमये शरीरं सृष्ट्वा शरीरे तद्ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म इति यत् ब्रह्मपदार्थः तत् शरीरे प्रविशति। तत् शरीरे कथं प्रविशति, कुतः प्रविशति, कदा प्रविशति, तत्र क्रमः दृष्टः। प्रपदं नाम पादाग्रम्। अस्माकं पादः अस्ति, पादस्य अग्रभागः।
पादस्य अग्रभागस्य प्रपद इति संज्ञा प्रपद तं प्रपदाभ्यां प्रापद्यत ब्रह्म इमं पुरुषं नाम इमं पुरुषं पुरुषशरीरं तद् ब्रह्म पादाग्रभागात् अन्तः प्रविशति सः प्रवेशः प्राणसहितस्य प्रवेशः स च प्रवेशः गर्भावस्थायां तृतीये मासि एव भवति तस्मात् तृतीयमासात् परं गर्भस्रावे अशौचं भवति यतोहि तत्र प्राणः अस्ति मासत्रयात् पूर्वं स्रावे अशौचं न भवति यतोहि तत्र जीवः नास्ति प्राणः नास्ति एवं तत् सृष्ट्वा तदेवानुप्राविशत् तैत्तिरीयोपनिषदि वाक्यमस्ति खलु तत् सृष्ट्वा तदेवानुप्राविशत् तर्हि कथं प्राविशत् तद् अत्र दर्शितं तत्र केवलं तत् सृष्ट्वा तदेवानुप्राविशत् एतावदेव कथितं किञ्च तस्य प्रवेशः कथं केन मार्गेण तत् तत्र नास्ति तदत्र अस्ति यद्यपि सर्वगतस्य ब्रह्मणः प्रवेशः न सम्भवति ब्रह्म सर्वगतं तर्हि प्रवेशः कथं तथापि प्राणोपाधिकस्य प्राणप्रवेशेनैव प्रवेशः उपचर्यते प्राणस्य प्रवेशः प्राणः उपाधिरेव ब्रह्मणः प्राणस्य स्वातन्त्र्यं नास्ति ब्रह्मणः उपाधित्वेनैव प्राणः तस्मात् प्राणेन सहितं ब्रह्म प्रविशति इति तात्पर्यम् अयमेव अंशः मैत्रायणीयशाखायाम् अस्ति स वायुमिवात्मानं कृत्वा अभ्यन्तरं प्राविशत् वायुमिव आत्मानं कृत्वा अभ्यन्तरं प्राविशत् वायुम् इव इति यस्मात् पादाग्राभ्यां प्रवेशः तस्मात् प्रापद्यत उभाभ्याम् इति व्युत्पत्त्या पादाग्रयोः प्रपदत्वं पादाग्रभागस्य प्रपदम् इति संज्ञा कथम् आगता तर्हि इतः ब्रह्म अन्तः प्रविष्टं प्रापद्यत प्रापद्यत इति व्युत्पत्त्या प्रपदम् इति शब्दः जातः यस्मात् अवयवार्थः तयोः अस्ति तस्मात् लोके शाब्दिकाः प्रपदे इत्यनेनैव शब्देन पादाग्रद्वयं व्यवहरन्ति प्रपदे इत्युक्तौ पादाग्रद्वयं मनुष्यशरीरेषु पादाग्रसद्भावात् तद्वारेण प्रवेशे गवादिशरीरेषु तदसम्भवः तत्र तु पादाग्रः प्रपदः इति अवयवः नास्ति न इति चेन्न गवादिशरीरेषु अपि शफशब्देन खुरशब्देन च तत्तद्देशे प्राणिभिः व्यवह्रियमाणानां पादभागानामेव प्रपदत्वात् गोः पादस्य संज्ञा भवति खुरमिति अश्वस्य पादसंज्ञा भवति शफः इति तत्र संज्ञाः भिन्नाः सन्ति किञ्च कार्यं तेषु शरीरेषु अपि प्राणसहितस्य ब्रह्मणः प्रवेशः तथैव भवति अस्तु पादाग्राभ्यां प्रविष्टं ब्रह्म कुत्र गच्छति शरीरे कथं गच्छति तस्य क्रमः अग्रे वदन्ति तदूर्ध्वमुदसर्पत् ता ऊरु अभवतां पादाग्राभ्यां प्रविष्टं ब्रह्म ऊर्ध्वम् उदसर्पत् ऊर्ध्वम् उदसर्पत् उदसर्पत् इति व्युत्पत्त्या ऊरु इति शब्दः जातः ता ऊरु अभवताम् इदानीं किं पादाग्राभ्यां प्रविष्टं सप्राणं ब्रह्म ऊरु मध्ये अस्ति किञ्च
इदं स्थानं मत्कृते न पर्याप्तं न समीचीनम् इति चिन्तयति। तर्हि किं तद्वदति उरु गृणीहि गृणीहि इति अब्रवीत्। गृणीहि स्वीकुरु गृणीहि इति अब्रवीत्। तत् उदरम् अभवत्। गृणीहि इति धातोः उदरम् इति शब्दः उत्पन्नः। गृणीहि इति व्युत्पत्त्या। गृणीहि इति कः वदति? प्राणः वदति। चैतन्यप्राणः, चैतन्यसहितः प्राणः यः उरु मध्ये अस्ति सः वदति गृणीहि। शरीर ऊर्ध्वभागं प्रति वदति गृणीहि। गृणीहि इत्यस्य अर्थः स्वीकुरु, निगरणयोग्यं विपुलच्छिद्रं कुरु। गृणीहि इत्यस्य अर्थः निगरणयोग्यं विपुलच्छिद्रं कुरु। नाम अत्र स्थानम् अधिकं नास्ति, इतोपि अधिकं विपुलं स्थानं कल्पय मदर्थम्। एवम् उपरितनं शरीरभागं प्रति ऊर्वोः अवस्थितं ब्रह्म अब्रवीत्। तस्य ब्रह्मणः सङ्कल्पवशात् तत्स्थानम् उपरितनम् उदरशब्दवाच्यं विपुलच्छिद्रम् अभवत्। अतः ऊर्वोः अपेक्षया उदरे अवकाशः अधिकः दृश्यते। तत्रापि पुनः तस्य सन्तोषः नास्ति। उदरे ब्रह्म प्रविष्टं किञ्च सन्तोषः नास्ति। तत्र स्थित्वा पुनः किं वदति? कुर्वेव मे कुर्वित्यब्रवीत्। तत् उरो अभवत्। ऊरु उदरम् उरः। ऊरु उदरम् उरः। उदरवर्तिनः मम भूयोपि विस्तीर्णमेव छिद्रं कुरु इति एवं ब्रह्मसङ्कल्पवशात् तदेतद् उपरितनं स्थानम् उरशब्दवाच्यं विपुलच्छिद्रम् अभूत्। प्राणकोशः। अत्रापि अक्षरसाम्यात् निर्वचनं द्रष्टव्यम्। अनयोः कुक्षि उरसोः ब्रह्मसङ्कल्पविशेषेण प्रीतिपूर्वकेण उत्पन्नत्वात् ब्रह्मध्यानप्रतीकत्वं दर्शयति। अत्रैव ब्रह्मणः निवासः इति कृत्वा केचन ध्यानं कृतवन्तः। ब्रह्मध्यानम्। उदरं ब्रह्मेति शार्कराक्ष्याः उपासते। शार्कराक्ष्याः इति केचन ऋषयः ते उदरं ब्रह्म उदरं ब्रह्म उदरं ब्रह्म इत्येव ध्यानं कृतवन्तः। हृदयं ब्रह्म हृदयं ब्रह्म हृदयं ब्रह्म इति आरुणयः ध्यानं कृतवन्तः। नाम सर्वं शरीरं ब्रह्मणः निवासस्थानमिति शनैः शनैः। किञ्च तत्रापि सः प्राणः तद्ब्रह्म स्थिरं न जातम्। इतोपि असन्तोषः। ऊर्ध्वन्त्वेवोदसर्पत् तच्छिरः आश्रयत्। यच्छिरः आश्रयत् तच्छिरोऽभवत्। तच्छिरसः शिरस्त्वम्। अस्य भागस्य शिरः इति नाम। आश्रयत इति व्युत्पत्त्या शिरः शब्दो जातः। तर्हि किम् आश्रयत? प्राणः आश्रयत, ब्रह्म आश्रयत। सप्राणं ब्रह्म आश्रयत। अस्तु, इतः अग्रे गन्तुम् अवकाशः नास्ति। तस्मात् अत्र आश्रयत नाम इमम् आश्रयं कृत्वा तत्र स्थिरम् अभवत्। तर्हि इदानीं किं? प्राणस्य ब्रह्मणः स्थानं शिरोभागः। शरीरे एषः मुख्यः। पादप्रभृति मस्तकपर्यन्तं यत् शरीरमस्ति तस्य मुख्यः भागः शिरः अभवत्। किमर्थम्? अत्र प्राणः तिष्ठति इति।
लोके वयं किं पश्यामः? अस्माभिः गृहं स्वीकर्तव्यं नूतनम् अथवा वासः कर्तव्यः। प्रत्येकः अपि कुत्र वासम् इच्छति? यत्र महाजनाः वसन्ति, यत्र ज्येष्ठाः श्रेष्ठाः वसन्ति, तेषां सहवासः मम भूयात् इति सर्वे चिन्तयन्ति खलु। कोऽपि अन्यत्र दूरे वस्तुं नेच्छति, अपि तु यत्र ज्येष्ठाः वसन्ति, श्रेष्ठाः वसन्ति, उत्तमाः वसन्ति, धनिकाः वसन्ति, तेषां मध्ये मम वासः भवेत्। समानानाम् उत्तमश्लोको अस्ति, एवं सर्वेषां भवति। अतः यतो हि प्राणः मस्तके अस्ति, अतः चक्षुः मस्तके, श्रोत्रं मस्तके, नासिका मस्तके, मुखं मस्तके, सर्वे मस्तके आगताः। अत्र किं अधिकानि इन्द्रियाणि, अधिकाः अवयवाः? अत्र तु केवलम् एकः एव। अत्र चक्षुः भवति चेत्, अत्र श्रोत्रं भवति चेत् न, किञ्च सर्वे अपि तस्य सान्निध्यम् इच्छन्ति, अतः सर्वे अत्रैव आगताः। तदेव अत्र कथनं ताः एताः शीर्षं श्रियश्रिताः चक्षुश्रोत्रं मनोवाक्प्राणः। शिरोभागे ता ब्रह्मणा सृष्टत्वेन श्रुतौ प्रसिद्धा एताः अस्माभिः अनुभूयमानाः श्रियः। नाम चक्षुरिन्द्रियं, श्रोत्रेन्द्रियं, घ्राणेन्द्रियं, रसनेन्द्रियं, एतेषां कृते श्रीः इति शब्दः अत्र प्रयुक्तः। एताः श्रियः, मनुष्यस्य श्रीः एताः। शरीरस्य श्रीः किं? चक्षुरिन्द्रियं। मनुष्यस्य शरीरस्य श्रीः श्रोत्रेन्द्रियं, शरीरस्य श्रीः घ्राणेन्द्रियं, शरीरस्य श्रीः वागिन्द्रियं, रसनेन्द्रियम्। एते सर्वेपि अत्रैव आगत्य स्थिताः। अस्तु, श्रयन्ते अस्मिन् श्रियः य एवमेतत् शिरसः वेद। श्रियः अस्मिन् श्रयन्ते, अतः शिरः इति। एतत् उपनिषद्वाक्यं वा? अत्र उपनिषद्वाक्यं, भाष्यकाराणाम् उपनिषद्वाक्यं। तत्र व्युत्पत्तिः वेदे एव अस्ति। वेदे एव, वेदे एव, वेदे एव व्युत्पत्तिः। कश्यपः पश्यपो भवति, वेदे एव अस्ति, अन्यत्र न। बह्व्यः व्युत्पत्तयः वेदः एव वदति। यतोहि अन्यथा जनाः इतस्ततः अर्थं नयन्ति इति वेदः स्वयमेव बोधयति। ता एता शीर्षं श्रियश्रिताश्चक्षुश्रोत्रं मनोवाक्प्राणश्रयन्तेऽस्मिन् श्रियो य एवमेतत् शिरसः वेद। एवं प्रकारेण विषयः प्रतिपादितः। तदनन्तरम् एते सर्वे चक्षुरादयः परस्परं स्पर्धां कृतवन्तः। अस्मासु श्रेष्ठः कः? चक्षुरिन्द्रियं वदति अहं प्रधानः, श्रोत्रेन्द्रियं वदति अहं मुख्यं, वागेन्द्रियं वदति अहं मुख्यं, घ्राणेन्द्रियं वदति अहं मुख्यं। वादः प्रवृत्तः, स्पर्धा प्रवृत्ता। अस्तु, तर्हि किं कर्तव्यं? केवलं कोलाहलेन कलहेन कार्यं न सिद्ध्यति, उपायेन कार्यं सिद्ध्यति। उद्यमेन सिद्ध्यन्ति कार्याणि, उपायेन सिद्ध्यन्ति कार्याणि। न मनोरथैः, न वादैः, न कोलाहलैः, उपायैः कार्याणि सिद्ध्यन्ति। उपायं चिन्तयामः इति कृत्वा ते उपायं चिन्तितवन्तः। अस्मात् शरीरात् उत्क्रामामः, तद्यस्मिन् न उत्क्रान्त इदं शरीरं पश्यति तदुक्तं भविष्यति। वयम् एकः शरीरं त्यजामः, यस्य त्यागेन शरीरं पतति सः प्रधानः, सः मुख्यः इति चिन्तयामः। अस्तु, तदानीं वागुलक्रामत्। प्रथमं वाक् अपगत। अवदन् अश्नन् पिबन् नास्तैव। अवदन् मूकः जातः, किञ्च भोजनं पानं सर्वं चलति, शरीरं सुष्ठु अस्ति, कापि हानिः नास्ति, केवलं
मूकत्वम् आगतं। चक्षुरुदक्रामत् अपश्यन् खादन् पिबन् अस्ति। श्रोत्रमुदक्रामत् अशृण्वन् खादन् पिबन् अस्ति। मन उत्क्रामत् मीलित इव अश्नन् पिबन् आस्तैव। अन्तः प्राणः उदक्रामत् तत् प्राण उत्क्रान्ते अपद्यत। अन्ते प्राणः उत्क्रान्तः। यदा प्राणः उत्क्रान्तः मनः अस्ति, चक्षुः अस्ति, वाक् अस्ति, श्रोत्रम् अस्ति, किञ्च प्राणः नास्ति। किं जातं? शरीरं पतितं। स्पर्धे प्राणः नास्ति किल, स्पर्धे अस्ति अस्ति सर्वैः सह। तदेव पतनं शरीरशब्दनिर्वचनेन प्रपञ्चयति। अनेन कारणेनैव अस्य पिण्डस्य शरीरम् इति नाम जातम्। इदं पिण्डं शरीरमिति किमर्थं वदामः? तदपि वेदे एव। तद् अशीर्यत अशारीति तच्छरीरम् अभवत्, तच्छरीरस्य शरीरत्वम्। एतेषां निर्गमनेन इदं पतितम्। अशीर्यत, अनेन अशीर्यत, अतः शरीरम् अशीर्यत इति व्युत्पत्त्या शरीरमिति जातम्। शीर्यते इत्युक्ते कः अर्थः? नश्यति। नश्यते। यत् पतितं शरीरं तत् क्षीर्णमभूत्, अवयवविश्लेषेण विनष्टमभूत्। अतः लोके प्राणरहितं शरीरं दृष्ट्वा एतत् अशारी विशीर्णमभूत् इत्येवं वर्णयन्ति। तच्च शीर्णत्वयोग्यत्वात् शरीरमभूत्। शीर्णं भवति अतः शरीरम्। शीर्यते हवा अस्य द्विषन् पाप्मा भ्रातृव्यः परास्य द्विषन् पाप्मा भ्रातृव्यो भवति एवं वेद। यः मनुष्यः एवं शरीरत्वं नाम शरीरस्य शरीरत्वं किम् इति ज्ञात्वा उपासनं करोति, तस्य ये शत्रवः अत्र मुख्यः शत्रुः अज्ञानं। वेदितुः द्वेषं कुर्वन् पापरूपः शत्रुः विशीर्णो भवति। कथञ्चित् अविशीर्णत्वे अपि परा भवति, तिरस्कृतो भवति। यः एवं जानाति। अस्तु, इदानीम् इदं शरीरं पतितं। प्राणोत्क्रमणस्य देहपतनहेतुत्वम् अभिधाय प्राणप्रवेशस्य देहोत्थापनहेतुत्वम् अभिधातुं पुनरपि संवादं समयबद्धं च दर्शयति। इदानीं सर्वे बहिः सन्ति, शरीरं पतितमस्ति, पुनः सर्वेषां मध्ये वादः। एतावता वयं न अङ्गीकुर्मः, एतावता अस्माभिः न ज्ञातम् अस्मासु श्रेष्ठः कः इति। अस्तु, तर्हि इदानीं किं कुर्मः? एकः शरीरे प्रविशति। यस्य प्रवेशेन शरीरम् उत्तिष्ठति सः मुख्यः इति अङ्गीकुर्मः। अस्तु, तदानीं वाक् प्राविशत् अशयदेव। वाक् प्रविष्ट, किञ्चित् शरीरं पतितमस्ति। चक्षुः प्राविशत् अशयदेव, श्रोत्रं प्राविशत् अशयदेव, मनः प्राविशत् अशयदेव, प्राणः प्राविशत् तत्प्राणे प्रपन्न उदतिष्ठत्। यदा प्राणः प्रविशति तदानीं शरीरम् उदतिष्ठत्। यतो हि उदतिष्ठत् प्राणप्रवेशेन, अतः शरीरे प्राणः उक्थवाच्यः। शरीरे उक्तः कः? उक्तं किं? तर्हि प्राणः। एवं प्रकारेण निरूपितम्। ब्रह्माण्डे उक्तत्वं पूर्वं निरूपितं, शरीरे उक्तत्वम् एवं प्रकारेण निरूपितम्। एवं विद्या ऋषीणां वेदस्य बोधनशैली एवम् अस्ति। उक्तत्वम् इत्युक्ते उत्तिष्ठति इति। उक्तत्वम् इत्युक्ते उत्तिष्ठति इति। श्रेष्ठम् उदतिष्ठदिति सत्यम्। उदतिष्ठ तत् उक्तमभवत्।
तदानीं सर्वे नाम चक्षुः श्रोत्रं मनः वाक् एते सर्वे आगत्य त्वमुक्तमसि त्वमेदं सर्वमसि तव वयं स्मः त्वमस्माकमसि इति प्राणस्य ज्येष्ठत्वं श्रेष्ठत्वम् उक्तत्वम् अङ्गीकृतवन्तः। अतः प्राणः एव शरीरे उक्तपदवाच्यः इति अस्माभिः स्वीकर्तव्यम्। एवं प्रकारेण तृतीये खण्डे विचारः अस्ति। अयमेव विषयः अष्टमे मण्डले एकस्मिन् मन्त्रे प्रतिपादितः अस्ति। त्वयदिन्द्रयुजा वयं प्रतिब्रुवीम हि स्पृधः त्वमस्माकं तवस्मसि। श्वः आगमिष्यति, षष्ठे अष्टके अस्ति। हे प्राणरूप परमेश्वर, वयं चक्षुराद्याः प्राणाः त्वयैव सह योगेन रसयोगेन ताम्रमिव त्वद्योगेन लब्धवीर्याः सन्तः प्रतिब्रुवीमहि निराकरिष्यामः। अतः त्वम् अस्माकं स्वामी वयं च त्वदीयाः भृत्याः। अस्माकं स्वामी त्वमेव वयं तु तव भृत्याः दासाः इति स्वीकृतवन्तः। एवं चतुर्थे खण्डे विचारः। तदनन्तरम् अहमुक्तमस्मि इति विद्यात् इति उपासनादौ सर्वेषु अपि वक्ष्यमाणगुणेषु अनुवृत्त्यर्थं यः अयम् अहङ्ग्रहविधिः उक्तः सः एव ताम् अनुवृत्तिं दर्शयितुं पुनरपि प्राण उक्तमित्येव विद्यात् इत्यनूदितः। वस्तुतः अहमुक्तमस्मि एतावत्पर्यन्तं गन्तव्यमस्ति। पृथिवी उक्तं, निष्कैवल्यशस्त्रमुक्तं, वायुः उक्तम्, अन्तरिक्षमुक्तम्, एतत् सर्वं प्रतिपादितं। शरीरे प्राणः उक्तम् इति प्रतिपादितं। गन्तव्यं किम्? अहमुक्तमिति। तत्र गन्तुम् इदानीं शनैः शनैः इतोपि सूक्ष्मं बोधयन्ति। तत्र आदौ प्राणस्यैव ज्येष्ठत्वं श्रेष्ठत्वं बहुभिः प्रकारैः वर्णयन्ति। तत्र कालरूपं कथं प्राणस्य स्वाधीनमस्ति, कालापेक्षया अपि कथं प्राणः उक्तम् इति निवेदयितुम् अग्रे आरभ्यते विद्या। तन्देवाः प्राणयन्त स प्रणीतः प्रातायत प्रातायेति तत्प्रातरभवत् समागादिति तत्सायमभवत् अहरेव प्राणो रात्रिरपानः। त्वमस्माकं तवस्मसि इति कृत्वा सर्वे देवाः प्राणं प्राणयन्त, नाम प्राणस्य बलं वर्धितवन्तः। बलं विष्णोः प्रवर्धतां यथा रामायणे अस्ति। सर्वे प्राणस्य स्तुतिं कृतवन्तः, तेन प्राणस्य बलम् अधिकं जातम्। इदानीं सर्वे प्राणस्य दासाः, भृत्याः, सेवकाः, सैनिकाः। तस्मात् इदानीं ससैन्यः सभृत्यः प्राणः इतोपि बलवान् जातः। एतावत्पर्यन्तं तु प्राणः केवलं प्राणनम् एव कुर्वन् आसीत्। किञ्च इदानीं चक्षुरिन्द्रियेण सः द्रष्टापि भवति, श्रोत्रेन्द्रियेण सः श्रोतापि भवति, मन इन्द्रियेण मन्ता अपि भवति, वागिन्द्रियेण वक्ता अपि भवति। नाम द्रष्टा श्रोता मन्ता वक्ता वस्तुतः प्राणः एव। प्राणाभावे चक्षुषः द्रष्टृत्वं नास्ति, श्रोत्रस्य श्रोत्रत्वं नास्ति, मनसः मननत्वं नास्ति। वस्तुतः एतत् सर्वं प्राणः एव करोति। एवं प्रकारेण प्राणस्य स्तुतिं कृतवन्तः सर्वे। प्राणं प्राणयन्तः, तन्देवाः प्राणयन्तः, तस्य बलं वर्धितवन्तः। तेन बलिष्ठः सः प्राणः प्रणीतः प्रातायत सः विस्तृतः अभवत्।
प्राणस्य विस्तारो जातः, बलिष्ठस्य प्राणस्य विस्तारो जातः। विस्तारेण किं जातं? प्रातः इति शब्दो जातः। ता धातुः विस्तारार्थे तायते, येन यज्ञस्तायते सप्तहोता, ता धातुः विस्तारार्थे। प्रकर्षेण तायते, प्रकर्षेण विस्तृतो भवति। वस्तुतः प्रातः इति शब्दः कालवाचकः, किंच लोके यद्यपि कालवाचकः, किंच प्रातः इति शब्दः प्राणसम्बद्धः। यतोहि प्रकर्षेण विस्तृतः प्राणः, सः अस्मिन् काले इति कारणेन कालस्य नाम प्रातःकालः इति जातम्। एवं तदेव वयं पश्यामः, यदा प्रातःकालो भवति तदा सर्वाणि इन्द्रियाणि कार्येषु प्रवर्तन्ते, सर्वेषां कृते विस्तृतः प्राणः उपलब्धो भवति। अयमेव प्राणस्य विस्तारः। स्वभृत्यरूपान् वागादींस्तद्गोलकेषु प्रकर्षेण प्रसारितवान्। नाम निद्रायां इंद्रियेषु प्राणः अल्पः भवति, तस्मात् सर्वाणि इन्द्रियाणि पिहितानि भवन्ति, स्वकार्यं कर्तुं न प्रवर्तन्ते। यदा तेषु प्राणः प्रविशति तदा एव चक्षुः उन्मीलनं भवति, तदा एव रूपं दृश्यते, तदा एव शब्दः श्रूयते। प्राणप्रवेशेन सः एव प्रातःकालः। प्राणः इति नित्यबहुवचनान्तं नहीं अपि अस्ति। प्राणाः, हाँ, प्राणाः तत्तु प्राणः प्राणो प्राणाः न न, प्राणाः इति नित्यबहुवचनान्तं नास्ति वा? नास्ति नास्ति। प्राणो व्यानो पानः वेदे सर्वत्र प्राणः इति एकवचनान्तप्रयोगः एव। प्राणः इति भवितुमर्हति, एकवचनं द्विवचनं बहुवचनं भवितुमर्हति। सर्वदा बहुवचनेन एव वक्तव्यम् इति मया ज्ञातम्, एवं वा? परन्तु दोषयुक्तं स्यात्। प्रथमवारम् अहं शृणोमि। वायुर्वह्नि प्रजा प्राणः उत्तरभाकरः इति अपि अस्ति। सर्वत्र प्राणः इति एकवचनं। परन्तु तथापि अहं श्रुतवान्। एवं वा? तत्तु सर्वत्र भवति। अस्तु, एवं अत्र एकवचनं गृहीत्वा प्राणस्य उक्तत्वं उक्तत्वं ज्ञातुं तद्वारा आत्मज्ञानम् अनुभोक्तुं अग्निहोत्रादि कर्माणि आवश्यकानि वा इत्यत्र सम्बन्धः तत्र उक्तं वा? तत्र चित्तशुद्धिः इति सत्यं सत्यं अस्ति, तदनन्तरम् एव एतद् आवश्यकम् इति एव। एषः अपि विषयः प्राणोपासनाप्रकरणे द्वितीयाध्याये एषः विषयः आगच्छति। इदानीं प्रथमः अध्यायः चलति, द्वितीयाध्याये सः विषयः आगच्छति। तत्र गच्छामः वा? एतत् सर्वं पश्यामः वा? क्रमेण गच्छामः वा? क्रमेण क्रमेण अस्तु, यथाविधिः यथा भवन्तः इच्छन्ति तथा। तथैव सः एव प्राणः समागात्, नाम आत्मानं सङ्कुचितवान्। नाम प्राणस्य प्रसरः यत्र यत्र अस्ति सर्वतः स्वशक्तिः सन्निकृष्य सः लघु जातः। समागात् संकोचं प्राप्तवान्। समागात् इति व्याख्यया व्युत्पत्त्या सायम् इति शब्दो जातः। सायम् इति शब्दः कथं जातः? प्रातः इति शब्दं कथं जातः? तदपि वेदः एव वदति। अन्यथा वयं कथं ज्ञास्यामः प्रातः इत्यस्य कः अर्थः? तर्हि एवं समागात्
तत् सायम् अभवत्। एवं प्राणस्यैव व्यवहारः कालरूपेणापि दृश्यते इति प्राणापानव्यापारौ अहोरात्ररूपत्वेन ध्येयौ। दिवा प्राणस्य व्यवहारः, रात्रौ अपानस्य व्यवहारः एवम् अहोरात्ररूपेण नाम कालरूपेणापि तौ एव ध्यातव्यौ इति कथितम्। इदानीम् अग्रे पुनः वदन्ति कालात्मकत्वम् उक्त्वा देवतात्मकत्वं दर्शयति। यथा प्राणः कालात्मकः अस्ति, यथा शरीरे सर्व इन्द्रियात्मकः। शरीरे उक्तमस्ति सर्व इन्द्रियात्मकः नाम सर्व इन्द्रियाणां स्वामी अस्ति। सर्वाणि इन्द्रियाणि तस्य स्वामित्वं स्वीकृतवन्तः, तस्य दास्यम् अङ्गीकृतवन्तः। इदानीं तस्यैव प्राणस्य देवतात्मकत्वं दर्शयन्ति। वागग्निश्चक्षुरसावादित्यश्चन्द्रमा मनोदिश श्रोत्रं स एष प्रहितां संयोगः अध्यात्मम्। अग्निर्वाग्भूत्वा मुखं प्राविशत्। वाक् इत्युक्तौ अग्निः, वाक् इत्युक्तौ अग्निः। चक्षुः इत्युक्तौ आदित्यः, मनः इत्युक्तौ चन्द्रमाः, श्रोत्रम् इत्युक्तौ दिशः। यथा प्राणः कालात्मकः तथैव अग्नि आदित्य चन्द्रमा दिङ्मयश्च। पुरुषसूक्ते अस्ति। बहुत्र अस्ति, पुरुषसूक्ते अपि अस्ति। प्राणः सर्वमयः देवतामयः अपि इति अग्रे प्रतिपादितम्। अद उ आविरधि दैवतम् इत्येतदुक्तं भवति। एवं प्रकारेण प्राणस्यैव देवतात्वम् उक्त्वा प्राणस्य वागग्न्यादिरूपत्वध्यानं प्रशंसितुं वाक्रूपम् अग्निरूपम् आदित्यरूपं दिशोरूपम् अपि प्राणस्य एव तादृशमेव ध्यानं कर्तुं शक्यते, कर्तव्यं, पूर्वं कृतवन्तः। तत् निदर्शयितुम् अग्रे वदन्ति एतद्धस्मो वै तद्विद्वानः हिरण्यदन्वैदः। हिरण्यदन् विदस्य पुत्रः हिरण्यदन् इति कश्चन ऋषिः। सः एतं विज्ञाय एवं प्रकारेण एव प्राणस्य उपासनं कृतवान्। तेन इदम् अध्यात्मम्, इदं श्रेष्ठम्, इदम् उक्तम् इति ज्ञातुं शक्यते। एवं विषयमुक्त्वा अनीशानानि हवा अस्मै भूतानि बलिं हरन्ति य एवं वेद। यः एवं प्रकारेण वागग्न्यादीनां प्राणरूपत्वं, कालस्यापि प्राणरूपत्वं, सर्वेन्द्रियाणां प्राणाधीश्वरत्वं जानाति, उपासते। अनीशानि हवा अस्मै भूतानि बलिं हरन्ति। सर्वाणि भूतानि अस्मै उपासकाय यद्यदावश्यकं तत्तत् सर्वं समर्पयन्ति। नाम एषः पूर्णः भवति। तस्य ईश्वरः अन्यः न भवति, सः एव सर्वेषाम् ईश्वरः भवति इति तात्पर्यम्। एवं प्राणस्य स्वरूपम् उक्त्वा इतोपि एकम् अंशम् अग्रे वदन्ति तस्यैव प्राणस्य सत्यत्वरूपं गुणान्तरं ध्येयत्वेन विधत्ते। अन्यः कश्चन गुणः प्राणस्यैव। वयं सत्यं सत्यम् इति वदामः, सत्यभाषणं सत्यमेव जयते, सत्यं वद। सत्यं नाम किं? सत्यम् अपि प्राणस्यैव स्वरूपम् इति वदति वेदः। सा विद्या एवमस्ति तत् सत्यं सदिति प्राणस्ति इत्यन्नयमित्यसावादित्यस्तदेतत् त्रिवृदिव वै चक्षुः शुक्लं कृष्णं कनीनिकेति स यदि हवा अपि मृषा भवति सत्योत्तरमहिवास्य वागुदितं भवति। तत्कथमिति वदन्ति तत् प्राणस्वरूपं सत्यशब्दवाच्यमिति ध्यात्वा तच्छब्दगतेषु अक्षरेषु त्रिषु प्राणान्नादित्यदृष्टयः कर्तव्याः। सत्यम् इति यः शब्दः अस्ति तत्र त्रीणि अक्षराणि सन्ति। सकारः, तकारः, यकारः। सत्यं खलु?
स तय सत्य तत्र तकारः हलन्तः अस्ति सकारः यकारः इमानि त्रीणि अक्षराणि किं कुर्वन्ति चक्षुषः स्वरूपं बोधयन्ति अक्षराणां यत् त्रिवृत् अस्ति तदेव चक्षुषि दृश्यते चक्षुः इति यद् वयं पश्यामः तत्र किमस्ति एकः श्वेतः भागः चक्षुः इति तत्र किं श्वेतः एकः विशालः भागः तन्मध्ये एकं कृष्णमण्डलं तन्मध्ये लघुकनीनिका एवं अवयवत्रयं चक्षुः इत्युक्तौ अवयवत्रयं तत्र यः श्वेतः भागः अस्ति श्वेतवर्णः सः प्राणस्य किम् अंशः प्राणस्य प्रतीको भागः सदिति प्राणः त इति अन्नं मध्ये यः बृहत् कृष्णवर्णः गोलकः सः अन्नस्य नाम पृथिव्याः अंशः मध्ये या कनीनिका यत् इन्द्रियमिति वदामः शुक्लं कृष्णं कनीनिका तत् आदित्यस्य नाम प्राणः अन्नम् आदित्यः एतेषां त्रयाणाम् ऐक्येन चक्षुः सिद्ध्यति चक्षुः भवति सत्यम् इति कथनेन एते त्रयः अपि देवाः गृहीताः भवन्ति एवं प्रकारेण सत्यशब्दाक्षरेषु ध्येयं स्वरूपं त्रिवृत् प्राणान्नादित्यैः त्रिगुणं चक्षुः अपि शुक्लादिरूपैः त्रिवृदेव त्रिगुणमेव चक्षुस्साम्यप्रदर्शनेन सत्याक्षरध्यानं प्रशस्य तद्गुणोपासनस्य फलं दर्शयति एवं प्रकारेण यः सत्यस्य सत्यत्वं जानाति सत्यं नाम चक्षुर्वै सत्यं चक्षुर्वै सत्यम् इति या प्रसिद्धिः लोके वेदे च चक्षुर्वै सत्यम् इति वेदवचनं लोके अपि तदेव प्रसिद्धम् इदानीमपि न्यायालयेषु प्रत्यक्ष यः प्रत्यक्षद्रष्टा सः प्रमाणं तत्र अन्यत् प्रमाणं नापेक्षते यदि प्रत्यक्षद्रष्टा नास्ति तर्हि पत्रम् आवश्यकम् अन्यानि प्रमाणानि आवश्यकानि किञ्च यदि अहं दृष्टवान् अहमिदमदर्शम् इति कश्चन वदति चेत् ओहो प्रमाणं तत्र कारणं किं यतोहि इदमेव सत्यम् इदं किमर्थं सत्यं यतोहि प्राणस्य विकासः प्राणस्यैव एषः गुणः एषः प्राणस्य गुणः सत्यम् इति यत् तत्त्वमस्ति सोऽपि प्राणस्य गुणः एवं प्रकारेण प्राणस्य गुणवैशिष्ट्यं बोधयति तेन किं भवति स यदि हवा अपि मृषा वदति सत्यं हैवास्योदितं भवति य एवमेतत् सत्यस्य सत्यत्वं वेद सः कदाचित् भ्रान्त्या किञ्चित् अनृतं वदेत् तथापि अस्य तद्वाक्यं सत्यम् एव उदितं भवति अनृतभाषणप्रत्यवायः एनं न स्पृशति इति अर्थः यतोहि तेन यद् दृष्टं तत् कथितं तद् यदि असत्यं स्यात् तथापि अनृतभाषणदोषः तस्मै न स्पृशति अयमेव विषयः इदानीं समापयामि सत्यं सत्यम् इदानीं समापयामि अयमेव विषयः यज्ञेषु यज्ञस्य आरम्भे दीक्षा भवति दीक्षणीयेष्टिः दीक्षासु सन्ति बह्व्यः दीक्षाः किञ्च मुख्या अन्तिमा दीक्षा भवति ऋतं वावदीक्षा सत्यं दीक्षा तस्मात् दीक्षितेन सत्यमेव वदितव्यं नियमः अस्ति आदेशः अस्ति दीक्षितः यदि असत्यभाषणं कुर्यात्
यजमानः आहिताग्निः यदि अनृतभाषणम् असत्यभाषणं कुर्यात् तर्हि अग्नयः तत्र न भवन्ति, तस्य यज्ञाः विच्छिन्नाः भवन्ति, यज्ञः सन्धिताः न भवन्ति, देवताः तत्र न तिष्ठन्ति। दीक्षितेन सत्यमेव वदितव्यं। तत्र पुनः विचारः मीमांसा वेदे एव। तस्मात् दीक्षितेन सत्यमेव वदितव्यम्। अथो खल्वाहुः कोऽर्हति मनुष्यः सर्वं सत्यं वदितुम्। कः मनुष्यः सर्वं सत्यं वक्तुं प्रभवति? नैव प्रभवति। यः कोऽपि मनुष्यः भवतु तस्य जीवने सर्वं सत्यमेव वक्तव्यमिति न सिद्ध्यति। कुतः? यतोहि प्रकृतिः एव तादृशी। सत्यसंहिता वै देवाः अनृतसंहिता मनुष्या इति। सत्यसन्धित्वं तु देवानाम्, अनृतसन्धित्वं मनुष्याणां। तर्हि पुनः कथं सत्यदीक्षा सिद्ध्यति? तर्हि तत्र पुनः उपायः। अयं विषयः ऐतरेयब्राह्मणस्य प्रथमाध्यायस्य अन्तिमे खण्डे आगच्छति। दीक्षणीयेष्टौ अन्तिमे। सर्वं सत्यं वदितुं सत्यसंहिता वै देवा अनृतसंहिता मनुष्या इति विचक्षणवतीं वाचं वदेत्। अतः विचक्षणवतीं वाचं वदेत्। दीक्षितः आहिताग्निः कदाचिदपि अविचक्षणवतीं वाक् न वदेत्। अविचक्षणवती वाक् न वदेत्, विचक्षणवतीं वाचं वदेत्। तर्हि विचक्षणवती वाक् इत्यस्य कः अर्थः? सम्यक् विचिन्त्य परिशील्य। न तदपि वेदः एव वदति। अस्माभिः ज्ञातुं न शक्यते इति। चक्षुर्वै विचक्षणं, चक्षुर्वै विचक्षणं, चक्षुर्वै विचक्षणं। तस्मादेव यद्दृष्टं तत् सत्यं। चक्षुर्वै विचक्षणं विहेनेन पश्यति इत्येतद्धवै मनुष्येषु सत्यं निहितं यच्चक्षुः। सत्यं निहितं यच्चक्षुः। मनुष्येषु यत् सत्यं निहितमस्ति तदेव सत्यं चक्षुरूपेण अस्ति। मनुष्येषु सत्यं चक्षुरूपेण। आरण्यके प्राणोपासना प्रकरणे यः अंशः आगतः, कर्मकाण्डे दीक्षिणीयेष्टौ। दीक्षिणीयेष्टिः इत्युक्तौ आरम्भे एव। दीक्षा अनन्तरमेव खलु यज्ञानुष्ठानम्। आरम्भे एव दीक्षा भवति। आरम्भे एव तत्रापि एषः एव विचारः। एवं वेदस्य अर्थपरिशीलनं यदि कुर्मः, अनेके उत्तमोत्तमाः भावाः, उत्तमोत्तमानि तत्त्वानि अत्यन्तं स्पष्टतया प्रामाणिकतया जगद्रक्षणपराणि उपकारीणि तत्त्वानि प्रादुर्भूतानि भवन्ति। एवं विज्ञानम् अन्यत्र कुत्रापि दृश्यते वा? अस्माभिः बहु पठितं, किञ्च इदं कदाचित् पठितं वा? न। एवम् अस्ति वेदार्थविचारः। तादृशस्य अत्यन्तं विशिष्टस्य सूक्ष्मस्य उत्तमस्य वेदार्थविचारस्य अवकाशः अवसरः अत्र इदानीं प्राप्तः इति वयं सर्वे सौभाग्याः। एषः संस्कृतमातुः अनुग्रहः। वन्दे संस्कृतमातरं। तस्याः अनुग्रहः नास्ति चेत् इदं सर्वं सिद्ध्यति वा? न सिद्ध्यति। अस्माभिः पूजिता सा संस्कृतमाता एवं प्रकारेण अस्मान् अनुगृह्णाति। अतः एव किं कर्तव्यं? संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तः वन्दे संस्कृतमातरम्। तादृशी सरस्वती सेवा, संस्कृतमातुः सेवा, उपासनम् अस्माकं जीवने नित्यं भूयात् इति तां सम्प्रार्थ्य परमात्मानं सर्वदेवतास्वरूपं
ಪ್ರಾಣಂ ಸಂಪ್ರಾರ್ಥ್ಯ ಅದ್ಯತನಂ ಚಿಂತನಂ ಸಮಾಪಯಾಮಿ. ಅಸ್ತು ವಾ? अहं ವೇದಾರ್ಥಸ್ಯ ಪ್ರಕಾಶೇನ ತಮೋಹಾರ್ದಂ ನಿವಾರಯನ್ ಪುಮರ್ಥಾಂಶ್ಚತುರೋದಯಾದ್ ವಿದ್ಯಾತೀರ್ಥೋ ಮಹೇಶ್ವರಃ. ಶಾಸ್ತ್ರಂ ಶಾರೀರಮೀಮಾಂಸಾ ದೇವಸ್ತು ಪರಮೇಶ್ವರಃ. ಆಚಾರ್ಯಾಃ ಶಂಕರಾಚಾರ್ಯಾಃ ಸಂತು ಮೇ ಜನ್ಮ ಜನ್ಮನಿ. ಕಾಯೇನ ವಾಚಾ ಮನಸೇಂದ್ರಿಯೈರ್ವಾ ಬುದ್ಧ್ಯಾತ್ಮನಾ ವಾ ಪ್ರಕೃತೆ ಸ್ವಭಾವಾತ್ ಕರೋಮಿ ಯದ್ಯತ್ ಸಕಲಂ ಪರಸ್ಮೈ ನಾರಾಯಣಾಯೇತಿ ಸಮರ್ಪಯಾಮಿ. ಓಂ ತತ್ಸತ್. ಸರ್ವೇಭ್ಯಃ ಧನ್ಯವಾದಾಃ, ಪ್ರಣಾಮಾಃ. अहं संस्कृत भवनगीतं वदामि. वदतु वदतु. स्वस्ति.